द्विजगत्यो परमेश्वर ऋषिः श्रीपाद श्री दत्तात्रेय स्वामी देवता संपूर्ण अनुग्रह प्रसाद सिद्ध्यर्थे रुद्रमंत्रैः विशेषेण विशेषद्रव्येण अन्योन्य श्रीराखीधर श्रीपाद दत्तात्रेय बृंद सहायेन रुद्रवाराभिषेचनं दत्तात्रेय स्वामिनं करिष्ये। आपातालनभस्थलान्त भुवन ब्रह्माण्डमाविस्फुरज्योतिस्फाटिकलिङ्गमूलि विलसत्। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। यात इषु शिवतमा शिवं बभूव दिक्षुश्रिताः सहस्रशो वैशाखो हेड ईमहे। असौ यो वसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वाभूतानि सदृष्टो मृडयातिनः। नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः। पतये नमो नम उच्चैर्घोषाय क्रन्दयते पत्तीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः। नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूनां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमः सृकाविभ्यो जिघागुंसद्भ्यो मुष्णतां पतये नमो नमोऽसिमद्भ्यो नक्तञ्चरद्भ्यः प्रकृन्तानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्चानां पतये नमो नमः इषुमद्भ्यो धञ्चवो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः। नम आव्याधिनीभ्यो विविध्यन्तीभ्यश्च वो नमो नम उगणाभ्यस्तृगोहतीभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमस्तक्षद्भ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृद्भ्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुग्भ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः। नमो भवाय च रुद्राय च नमः शर्वाय च पुण्याय च बुद्ध्रियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्यशान्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय नम इरिण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गक्वरेष्ठाय च नमो हरदय्याय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्याय च यथा नः शमसद्विपदे च दुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रो तनो मयस्कृति क्षयद्वीराय नमसा विधेमते वधन्वानि तन्मसि अस्मिन्महत्यर्नवेऽन्तरिक्षे भवा अधि नीलग्रीवाश्रितिकण्ठा ये पथां पथि रक्षय ऐलभृदाय व्युधः ये तीर्थानि प्रचरन्ति सृकावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे
प्रियङ्गवष्टमे नवष्टमे श्यामाकाष्टमे नीवाराष्टमे अस्माचमे मृत्तिकाचमे गिरयष्टमे पर्वताष्टमे सिगताष्टमे वनस्पतयष्टमे हिरण्यञ्चमे यष्टमे सीसञ्चमे त्रपुष्टमे इद्धमष्टमे बर्हिष्टमे वेदिष्टमे दिष्टिजाष्टमे सृजष्टमे जमसाष्टमे ग्रावाणष्टमे इद्धमष्टमे बर्हिष्टमे वेदिष्टमे दिष्टिजाष्टमे सृजष्टमे जमसाष्टमे ग्रावाणष्टमे स्वरवष्टम उपरवाष्टमे दिशवने च मे द्रोणकलशष्टमे वायव्यानि च मे पूतभृच्चम आधपनीयष्टम आग्नीध्रं च मे हविर्धानं च मे गृहाष्टमे सदष्टमे पुरोडाशाष्टमे पचताष्टमे वपृथष्टमे स्वगाकारष्टमे अग्निष्टमे कर्मष्टमेऽर्कष्टमे सूर्यष्टमे प्राणष्टमे श्वमेधष्टमे पृथिवी च मे दितिष्टमे दितिष्टमे द्यौष्टमे शक्वरी రంగులజ్యోతిషష్టమే పారాయణ చేశారు. దాంతో చేస్తే ఇంకా విశేషంగా ఉంటుంది. అది చరిత్ర స్వామి, దత్త చరిత్ర. నమో నమః. हरिः कृष्णो वासुदेवो माधवो मधुसूदनः जनकश्च शतानन्दो वेदवेद्यो पितामहः त्रिमूर्तिरूपो भगवान् दत्तात्रेयो गुरुं नमः पञ्चाननो महादेवो गौरीमानसभास्करः ब्रह्मवादो सुखासीनो सुरलोकवरप्रदः वेदाननो वेदरूपो मुक्तिमार्गप्रकाशकः त्रिमूर्तिरूपो भगवान् दत्तात्रेयो गुरुन्नमः कर्पूरगौरवर्णाङ्गो शैलजामनोरञ्जकः श्यामाभश्रीनिवासो यो भक्ताञ्चितदायकः पीतरत्नाङ्गवर्णाङ्गो गायत्र्यात्मा केशवो माधवो हरिः अष्टाक्षो वेदसारङ्गो श्रीसुतो यज्ञकारणः त्रिमूर्तिरूपो भगवान् दत्तात्रेयो गुरुं नमः दिग्बाहो मण्डिता देवो मृडानी प्राणवल्लभः नागप्रियो भूतनाथो जगत्संहारकारकः भुवनेशो भयत्राता माधवो भूतपालकः विधातारवृद्धक्रूरपिशाचेशो शाम्भवो शुद्धमानसः शान्तो दान्तो महाधीरो गोविन्दस्तत्त्वसागरः अर्धुरद्धममहाभागो रजरूपो महर्षिकः त्रिमूर्तिरूपो भगवान् दत्तात्रेयो गुरुन्नमः चर्माम्बरधरो देवो लीलाताण्डवकौशलः पीताम्बरपरीतान् दत्तात्रेयो गुरुन्नमः शीलानसुनवर्दश्च शतुर्भानुः अरुणो विरजो धाता भक्तमानसबोधकः पद्मासनो पद्मवेत्ता हंसमानसपञ्जरः त्रिमूर्तिरूपो भगवान् दत्तात्रेयो गुरुन्नमः इत्येवं दत्तहृदयम् एकभक्त्या पठेन्नरः भुक्तिमुक्तिप्रदं लोके दत्तसायुज्यमाप्नुयात् धनकामे पुत्रकामे नानाकामे हसेम्यं त्रिषु लोकेषु दुर्लभं साक्षात्कारप्रदं स्तोत्रं सत्यं सत्यं वदाम्यहम् प्रत्येकं श्लोके कृत्वा पठं विचेक्षणः तेन सान्निध्यता शीघ्रं दत्तात्रेयस्य जायते अवधूतचिन्तन श्री गुरुदेव दत्ता दत्तात्रेय भगवानु की श्रीपाद श्रीवल्लभ स्वामी की जय। क्रुद्धक्रूरपिशाचेशो शाम्भवो शुद्धमानसः शान्तो दान्तो महाधीरो गोविन्दस्तत्त्वसागरः अर्धुरद्धममहाभागो रजरूपो महर्षिकः त्रिमूर्तिरूपो भगवान्
దత్తాత్రేయో గురున్నమః చర్మాంబరధరో దేవో లీలాతాండవకౌశలః పీతాంబరపరిధానో మాయాచక్రాంతరాత్మనాన్ కర్మాంగవస్త్రభూషో యో జగత్కారణకార్యధృతు త్రిమూర్తి